तो भवन्तः न दर्शयितुम् इच्छन्ति, अहम अहम द्रष्टुम् इच्छामि। तो मध्ये व्यवधानं किम् आगतं? भवद्भिः कः उपायः कल्पितः? यद साधनमस्ति ज्ञानस्य तद साधनस्य पिधानं कृतम्। अर्थात जिस माध्यम से आचार्य छात्र को देख सकता है, अगर अपने को वो नहीं देखने देने चाहता तो मध्य का जो साधन है उस साधन का उन्होंने विधान कर दिया, यानी बंद कर दिया। तो एन यह आत्मानं दर्शयितुं न इच्छति, अतः तो यह आत्मानं दर्शयितुं न इच्छति तस्यैव अपादान संज्ञा भवति। और यह आत्मानं दर्शयितुं न इच्छति, किंतु कस्मात् न दर्शयितुम् इच्छति, कस पुरतः स न गन्तुम् इच्छति। तो यस्मात् आत्मकर्तृकं दर्शनं न इच्छति सः तस्यैव अपादान संज्ञा भवति। यदि अहम द्रष्टुम् इच्छामि, भवान् स्वकर्तृक दर्शनं न कारयितुम् इच्छति, तदा यह दर्शनम् इच्छति तस्यैव अपादान संज्ञा। और यह यस्मात् दर्शयितुं न इच्छति तस्यैव अपादान संज्ञा। अर्थात एकः जनः द्रष्टुम् इच्छति, अपरः जनः स्वकर्तृक आत्मानं न दर्शयितुम् इच्छति। तो यस्मात् न दर्शयितुम् इच्छति, जिससे वो छिप रहा है, जिससे वो जिसको नहीं दिखाना चाहता है, उसी की अपादान संज्ञा होती है। यथा मातुः निलीयते कृष्णः। तो मातुः निलीयते कृष्णः इत्यत्र कृष्ण शब्दः कर्तृवाचकः। निलीयते अर्थात व्यवधानानुकूलो व्यापारः, जिसको हिंदी में कहते हैं छिपना। निलीयते का अर्थ होता है स्लिंग श्लेषणे धातु से निलीयते होता है, और नी उसमें उपसर्ग है निलीयते। तो निलीयते अर्थात अदर्शनानुकूलो व्यापारः, ज्ञानाभावानुकूलो व्यापारः। तो कृष्णः मातुः निलीयते, मातुः इच्छा अस्ति यदहं कृष्णं दृष्टवान् यदयं किं करोति। कृष्णस्य इच्छा अस्ति यद मातुः मां न द्राक्षीत, मातुः मां न द्राक्षीत। तो कृष्ण की इच्छा है कि माता मुझे न देखे, और माता की इच्छा है कि कृष्ण मेरे नजर के आंखों के सामने ही रहे। तो माता की देखने की इच्छा है और कृष्ण आत्मकर्तृक दर्शना भाव चाहता है। तो कस्मात् आत्मकर्तृकम दर्शनाभावम इच्छति, तो मातरम प्रति आत्मकर्तृक दर्शनाभावम इच्छति कृष्णः। अतः यह कर्ता प्रकृते देवदत्त रूपः कर्ता आत्मकर्तृकम दर्शनाभावम मातरम प्रति इच्छति। अतः मातुः इत्यस्य अपादान संज्ञा मातुः निलीयते कृष्णः। उपाध्यायात् निलीयते छात्रः। एवमेव अन्यानि अपि उदाहरणानि भविष्यन्ति। उपाध्यायात् निलीयते छात्रः, पितुः निलीयते पुत्रः, पितुः निलीयते पुत्रः। पुत्र पिता को नहीं देखने देना चाहता कि मैं क्या कर रहा हूँ, और पिता की इच्छा है कि मैं हमेशा देखता रहूं कि ये क्या कर रहा है। तो क्यों कम उपायं करोति यदि छिपति मध्य व्यवधानम आगच्छति, अतः तस्य ज्ञानम न जायते। तो पितुः निलीयते पुत्रः। अग्रिमम् उदाहरणं किमस्ति? अंतरधौ इति किम्? अंतरधौ इति किम्? यदा कश्चन जनः उपायं करोति यद अयं मां न द्राक्षीत, जब कोई व्यक्ति यह उपाय करता है कि मुझे ये न देखें,
देखने न पावे, इसके लिए जब उपाय करता है तभी अपादान संज्ञा होती है। यदि उपाय नहीं करता, व्यवधान नहीं है, तो अपादान संज्ञा नहीं होती। इति मत्वैव पृच्छति अंतरधौ इति किम। अंतरधि शब्दस्य अर्थः मया कृतः यद अंतरधि अंतरधौ व्यवधानम व्यवधाने सति। तो अंतरधि व्यवधानम, यदा व्यवधानम भविष्यति तदैव यस्मात् स्वकर्तृक दर्शनाभावमिच्छति तस्य अपादान संज्ञा। यदि व्यवधानम नास्ति चेत तदा अपादान संज्ञा न भवति, तदा तु कर्म संज्ञैव भवति। यतः चौरान न दृदीक्ष्यते, चौरान न दृदीक्ष्यते इति सः इच्छति यदि चौराः माम न दृक्ष्येयुः, चौराः माम न पश्येयुः, तो चौराः माम न दृक्ष्येयुः इति उपायं करोति चेत् इच्छति, किंतु इच्छायाः सत्वेपि चौरेण दृष्टं सः उपायं न कृतवान्, व्यवधानं न जातम्, अतः तत्र चौरपदस्य अपादान संज्ञा न भवति, किंतु चौरपदस्य कर्म संज्ञैव भवति। अतः चौरान् न दृदृक्ष्यते। इच्छति ग्रहणं किम? इच्छति अर्थात यदा इच्छति। भवतु नाम, आप प्रकृति का ही उदाहरण लीजिए, भले इसका वीडियो बनेगा न जाने कितने लोग देखेंगे। आप छात्रावास में रहते हैं और छात्रावास में रहते हुए ये बहुत ऐसा कार्य करते हैं और ये चाहते हैं कि छात्रावास संबंधित जो भी व्यक्ति हैं वो न जान पावे, न देख पावे, ये आपकी इच्छा है। और ऐसी इच्छा होने पर भी ऋषि सोनी, यदि किसी व्यक्ति ने पकड़ लिया तो वहाँ आपकी इच्छा है कि यह व्यक्ति मुझे ऐसा कार्य करते हुए न देखे, फिर भी यदि देख लिया तो तत्र अपादान संज्ञा न भवति। भवन्तः सर्वे छात्रावासे वसन्ति। वसन काले, छात्रावास वसन काले बहूनि कार्याणि एवं कुर्वन्ति यत् छात्रावास संबंधिनः ये आचार्याः ये अधीक्षकाः सन्ति ते अधीक्षकाः मां न दृक्ष्युः, किन्तु एवं अस्याः एवं भूतायाः इच्छायाः सत्वेपि यदि छात्रावास अधीक्षकः पश्यति चेत ऋषि सोनी यद भवतां प्रकोष्ठे इदमस्ति तंत्रम इदमस्ति यंत्रम, यदि पश्यति अस्याम अवस्थायां क अपादान संज्ञा न भवति, किं भवति? कर्म संज्ञैव भवति। अतएव लिखम इच्छति ग्रहणम। भवान इच्छति, किंतु सत्याम इच्छायामपि यदि ज्ञानम जातम दर्शनम जातम तदा तु अपादान संज्ञा नैव भवितुमर्हति। तदेव लिखितम यद इच्छति ग्रहणम किम अदर्शने इच्छायाम सत्याम सत्यपि दर्शने यथा स्यात्। देखिए, अदर्शने इच्छायाम सत्याम, इच्छा अस्ति यद ज्ञानम न स्यात्, किंतु ऐसी इच्छा होने पर भी दर्शने यथा स्यात्, दर्शन होने पर अपादान संज्ञा ही हो, अन्य कोई संज्ञा न हो। जैसे देवदत्तात् यज्ञदत्तः निलीयते, छात्रः छात्रावास अधीक्षकात् निलीयते इति प्रकृतम उदाहरणं स्वीक्रियताम्। अधीक्षकात् छात्रः निलीयते। छात्रः इच्छति अधीक्षकः मां न पश्यतु, किंतु इच्छायाः सत्वेपि यदि अधीक्षकः पश्यति चेत् तदपि अपादान संज्ञैव भविष्यति। ये तो ही छात्रः इच्छति यदि मां न पश्यतु, किंतु इच्छायाः सत्वेपि पश्यति अधीक्षकः चेत् न काचित् चिंता, किंतु इच्छा तो तस्य
वर्तते एव, अतः इच्छा मात्र इच्छामादाय एव तत्र पादान संज्ञा। तो किम उदाहरणं भवितुमर्हति? कौमुदीकारेण आचार्य दीक्षितेन तु उदाहरणं दत्तं, यज्ञदत्तात् देवदत्तः निलीयते, अधीक्षकात् छात्रः निलीयते इति। अग्रिमं सूत्रमस्ति आख्यातोपयोगे। आख्यातः आंग उपसर्गक आख्यातोपयोगे इत्यस्मिन् सूत्रे द्वे पदे अस्तः। एकं पदमस्ति आख्यात, द्वितीयं पदमस्ति उपयोगे। उपयुज्यते इति उपयोगः। उपयुज्यते अस्मिन्, उपयुज्यते यः सः उपयोगः तस्मिन् उपयोगे। उपसर्गक युज धातोः घञ् प्रत्यये कृते सति उपयोगः इति भवति। सप्तम्याः एकवचने उपयोगे इति रूपं भवति। आख्यात आंग उपसर्गक आंग इत्युपसर्गात् चक्षिंख्याय इत्यस्मात् धातोः त्रिच प्रत्यये चक्षिंग इत्यस्य ख्या आदेशे कृते सति आख्यात आख्यात्री इति शब्दः भवति। प्रथमैकवचने आख्याता। त आख्यातो उपयोगे। आख्याता किं भवति, उपयोगः किं भवति? तो आख्याता वक्ता, उपयोगः नियम पूर्वक विद्या स्वीकरणम। नियम पूर्वक विद्या स्वीकरणम उपयोगः। उपयोग शब्दः प्रकृते अस्मिन्नेव अर्थे रूढः। नियम पूर्वक विद्यां यः स्वीकरोति तद कृते एव उपयोग शब्दस्य प्रयोगः, तस्यैव उपयोग इति संज्ञा। तो नियम पूर्वक विद्या स्वीकर्तृषु जनेषु उपयोग शब्दः रूढः। आख्याता किं भवति? तो आख्याता भवति वक्ता, अर्थात यस्मात् यह विद्यां ददाति और यश्च गृह्णाति। तो यह नियम पूर्वकं गृह्णाति सः उपयोगः, और यस्मात् गृह्णाति सः आख्याता। जो जिससे विद्या ग्रहण कर रहा है वह आख्याता हुआ, और जो नियम पूर्वक विद्या ग्रहण कर रहा है वह उपयोग हुआ। उपयोग शब्द इसी अर्थ में रूढ़ है। तो नियम पूर्वक विद्या स्वीकारे यानी उपयोगे। तो नियम पूर्वक विद्या स्वीकारे यह आख्याता, यह वक्ता भवति। यस्मात् विद्या स्वीक्रियते एवं भूतस्य आख्यातुः अपादान संज्ञा भवति। उदाहरणं किमस्ति तदेव विवरणे लिखितं नियम पूर्वक विद्या स्वीकारे। तो नियम पूर्वक विद्या स्वीकारे अयम अर्थः कस्य पदस्य? तो उपयोगे इति पदस्य अर्थः अस्ति नियम पूर्वक विद्या स्वीकारः। यतः तत्र सप्तमी, अतः अत्रापि नियम पूर्वक विद्या स्वीकारे इति सप्तम्यन्तं दत्तम्। उपयोगे इत्यत्र या सप्तमी विद्यते सा सप्तमी विषयतायाम् अस्ति। अतः उपयोग विषयतायां नियम पूर्वक स्वीकार विषयतायां वक्तुः यह विद्यां ददाति तस्य अपादान संज्ञा। यथा उपाध्यायात् किं लिखितम्? उपाध्यायात् अधीते कः? छात्रः। यतो हि अत्र कर्तृवाचकं पदं नास्ति, अतः कर्तृवाचकस्य पदस्य आक्षेपं कृत्वा वाक्यप्रयोगः करणीयः। छात्रः उपाध्यायात् अधीते। तो अधीते अध्ययनं करोति। किम्? एकस्मिन् दिने अध्ययनं करोति, या मासस्य 28 दिनं यावत् अध्ययनं न करोति। 30 दिनात्मके मासे मात्र दिनद्वये एव अध्ययनं करोति। इदम् अध्ययनं नियमपूर्वकं नास्ति। नियमपूर्वकम् अध्ययनं
एवं भूतम अध्ययनं भवितुमर्हति यद 30 दिनात्मके 30 दिनात्मके काले मास शब्दे 30 दिनात्मकस्य कालस्य वाचकः भवति मास शब्दः। तो 30 दिनात्मकेषु कालेषु एकस्मिन्नपि दिने यदि व्यवधानं न भवति सः भवति नियमपूर्वकं, तदेव भवति नियमपूर्वकं। यदि एकस्मिन् दिने आगत्य पठति, दिनद्वयम् आगत्य पठति, 28 दिनं यावत् न पठति चेत् नियम इति न जातम्। तो छात्रः उपाध्यायात् अधीते तो अत्र नियमपूर्वक विद्या स्वीकरणे, तो नियमपूर्वक विद्यां कः स्वीकरोति छात्रः। कस्मात् स्वीकरोति तस्य वक्ता कः अस्ति, तो वक्ता अस्ति उपाध्यायः। अतः उपाध्यायस्य अपादान संज्ञा। उपाध्याय शब्दस्यापि कः अर्थः भवति इत्येव इदमपि ज्ञातव्यं। तो उप समीप उपाध्यायः उप समीप आगत्य अध्यापयति इति उपाध्यायः। उपाध्यायस्य इदं कर्तव्यं यद् गत्वा अध्यापनं कारयतु। किन्तु गत्वा येषां जनानाम् अध्यापनं कारयति, यदि ते जनाः नियमपूर्वकम् अध्ययनं कुर्वन्ति चेत् तदा तु उपाध्यायेन या विद्या प्रदीयते तस्याः प्रदीयमानायाः विद्यायाः किमपि किञ्चित् फलं भवितुमर्हति। यदि नियमपूर्वकं न स्वीकुर्वन्ति ते जनाः तदा न किमपि फलं प्रतिभाति इति। तो उपाध्यायात् अधीते छात्रः। उपयोगे इति किम्? उपयोगे इति किम्? तो उपयोगे इत्यस्य फलं दत्तं नटस्य गाथां शृणोति। अस्य विवेचनात् पूर्वमेव एकः प्रसङ्गः मनसि आगतः। तं प्रसङ्गम् अवश्यमेव श्रावयितुमिच्छामि, अतः तत् श्रावयामि। नियमपूर्वक इति शब्दं श्रुत्वैव सः प्रसङ्गः मनसि आगतः। तत्र योगसूत्रे एकं सूत्रं विद्यते यद् अभ्यासवैराग्याभ्यां तन्निरोधः। तो अभ्यासवैराग्याभ्यां तन्निरोधः भवतु। कस्य निरोधः करणीयः इति न इदानीं कथयामि। अभ्यासवैराग्याभ्यां तन्निरोधः। तो अभ्यासः कः? तत्र अभ्यासस्य लक्षणं कृतं यत् स तु दीर्घकालनैरन्तर्य सत्कारासेवितः दृढभूमिः। दृढभूमिः अर्थात् निश्चयः। कश्चनपि छात्रः स्यात् पूर्वम् अयं निश्चयः कर्तव्यः यद् इदं कार्यम् अहं करिष्यामि। पूर्वं दृढभूमिः भवितव्या, अनन्तरं दीर्घकाल नैरन्तर्य सत्कारासेवितः इति पदत्रयं विशेषणत्वेन उपात्तम्। दीर्घकाल अर्थात् बहुकालं यावत् पर्यन्तं माने यावत् यदुद्दिश्य यत् कार्यम् उद्दिश्य या क्रिया भवद्भिर्विधीयते तस्य कार्यस्य यावत् प्राप्तिर्न भवेत् तावत् अप्रयासः करणीयः इति दीर्घकाल। अनन्तरं च नैरन्तर्यम् इदं न भवितुमर्हति यद् एकस्मिन् दिने प्रयासः विधत्तः पुनः मासं यावत् तूष्णीं स्थितः, अनन्तरं पुनः आगामि मासे वा एकस्मिन् दिने प्रयासः विधत्तः। तस्मिन् प्रयासे नैरन्तर्यं नास्ति। नैरन्तर्यं तस्मिन् एव प्रयासे भवितुमर्हति यत्र मध्ये व्यवच्छेदः न स्यात्। अपि च तृतीयं विशेषणमस्ति सत्कारासेवितः। सत्कार
श्रद्धापूर्वक यदि श्रद्धया किंचित कार्यं करोति चेत कश्चित् जनः तदा अवश्यमेव तत् कार्यस्य अवाप्ति तद् क्रियाजन्य फलस्य अवाप्तिः भवति, प्राप्तिः भवति। यदि निश्चयः नास्ति, श्रद्धा नास्ति, अथ च दीर्घकालता नास्ति, नैरन्तर्यं नास्ति, तदा न हि मनसि चिन्तने एव, मनसि चिन्तनेन कस्यचित् कार्यस्य प्राप्तिः, मनसि चिन्तनेनैव कस्यचित् फलस्य प्राप्तिः न भवति। अतः अतएव अत्र भगवता पाणिनिना उपयोगग्रहणं कृतम्। उपयोगग्रहणेन इदमेव सूचयति भगवान् पाणिनिः यदि अध्ययनं भवन्तः कुर्वन्ति चेत् या यत् किमपि कार्यं करोति चेत् नियमपूर्वकमेव कर्तव्यम्। यदि मध्ये व्यवधानं भविष्यति चेत् तदा तत् कार्यस्य तद् फलस्य प्राप्तिः न भवितुमर्हति। अतएव अग्रे प्रयोजनं पृष्टम् उपयोगे इति किम्। उदाहरणं दत्तं, नटस्य गाथां शृणोति। शृणोति इत्यत्र श्रवणानुकूलो व्यापारः। किम् अनुदिनं कश्चिदपि जनः किम् अनुदिनं नटं शृणोति न शृणोति। यतोहि नटः यस्मिन् दिने ग्रामे आगच्छति, नटः यस्मिन् दिने ग्रामे आगच्छति, आगत्य च स्वकीयं कौशलं प्रदर्शयति चेत् तस्मिन्नेव दिने जनाः नटं शृण्वन्ति। किन्तु किं संपूर्णे वर्षे यावन्त्यपि दिनानि भवन्ति, सर्वेषु दिनेषु किं ग्रामे नटः भवति स्म, होता था या भवति इदानीं न भवति। नट कभी भी, नट एक विद्या दिखाने वाला, वो भी वक्ता है, एक विद्या दिखाने वाला, लेकिन नट के द्वारा दिखाई जा रही जो विद्या है उस विद्या को 365 दिन कोई भी गांव का व्यक्ति नहीं देखता है। इसलिए तत्र नियम पूर्वक विद्या स्वीकरणं नास्ति। अस्ति यद्यपि वक्ता नटः यथा उपाध्यायः वक्ता तथा नटोपि वक्ता, नास्ति कश्चन उभयोर्मध्ये भेदः। भेदस्तु अयमेव वर्तते यद् उपाध्यायः अनुदिनं विद्यां ददाति अथ नटश्च नानुदिनं विद्यां ददाति। एतावता उभयोर्मध्ये अयमेव भेदः। अतः उपाध्यायः नियमपूर्वकं विद्यां स्वीकारयति।